श्री अच्युताष्टकम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभार्या चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवा जित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृद् वंशिकावादकः। पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विदुदुद्योतवत् प्रस्फुरद्वाससं प्राविडम्भोदवत् प्रोलसद्विग्रहम्। वन्यया मालया शोभितोरःस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलराजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः। हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं। वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु श्रीराब्धे तनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दो मुखे प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रियादानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्तासुरेश्वरः। नारायणी हृषीकेशः। पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः राज्यप्रदाखिलाधारो मायाकंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रहः रमा मुकुन्दः सुमुखी मुचुकुन्दवरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। राजा उवाच। श्रियः कान्त नमस्तेऽस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातन। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावना। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविना। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपरायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा। स्वात्मभिनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत्प्रसादाच्यतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मोदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे। विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये। वल्लवी वल्लभार्या चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवा जित श्रीनिधे। अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक। राक्षस शोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः। लक्ष्मणेनान्वितो वानरः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृत् वंशिकावादकः। पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विदुदुद्योतवत् प्रस्फुरद्वाससं प्राविडम्भोदवत् प्रोलसद्विग्रहम्। वन्यया मालया शोभितो रहस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलराजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु श्रीराब्धे तनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दो मुखे प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रियादानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो माया कंसविदारणः महेश्वरी महादेवो परमा पुण्यविग्रह। रमा मुकुन्दः सुमुखी मुचुकुन्द वरप्रदः वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारी सुवर्णकः मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातन। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावना। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविनम्। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देवविन्दैर् मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मोदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इन्दिरामन्दिरं चेतसा सुन्दरं देवकीनन्दनं नन्दनं सन्दधे विष्णवे जिष्णवे शङ्खिने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभार्या चितायात्मने कंसविध्वंसिने वंशिने ते नमः। कृष्ण गोविन्द हे राम नारायण श्रीपते वासुदेवा जित श्रीनिधे अच्युतानन्त हे माधवाध्योक्षज द्वारकानायक द्रौपदी रक्षक राक्षसशोभितः सीतया शोभितो दण्डकारण्यभूपुण्यताकारणः लक्ष्मणेनान्वितो वानरः सेवितो गस्त्यसम्पूजितो राघवः पातु माम्। धेनुकारिष्टको निष्टकृद्वेक्षिणां केशिहा कंसहृत् वंशिकावादकः पूतनाकोपकः सूरजाखेलनो बालगोपालकः पातु मां सर्वदा। विदुदुद्योतवत् प्रस्फुरद्वाससं प्राविडम्भोदवत् प्रोलसद्विग्रहं वन्यया मालया शोभितोरहस्थलं लोहिताङ्घ्रिद्वयं वारिजाक्षं भजे। कुञ्चितः कुन्तलराजमानाननं रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कणप्रोज्ज्वलं किङ्किणीमञ्जुलं श्यामलं तं भजे। अच्युतस्याष्टकं यः पठेदिष्टदं प्रेमतः प्रत्यहं पुरुषः सस्पृहं वृत्ततः सुन्दरं कर्ति विश्वम्भरस्तस्य वश्यो हरिर्जायते सत्वरम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं। श्रीर्विष्णुः कमलासारङ्गी लक्ष्मीर्वैकुण्ठनायकः पद्मालया चतुर्बाहु श्रीराब्धे तनयाच्युतः। इन्दिरा पुण्डरीकाक्षा रमा गरुडवाहनः भार्गवीशेषपर्यङ्को विशालाक्षी जनार्दनः। स्वर्णाङ्गी वरदो देवी हरिरिन्दुमुखी प्रभुः सुन्दरी नरकध्वंसी लोकमाता मुरान्तकः। भक्तप्रियादानवारिः अम्बिका मधुसूदनः वैष्णवी देवकी पुत्रो रुक्मिणी केशिमर्दनः। वरलक्ष्मी जगन्नाथः कीरवाणी हलायुधः नित्या सत्यव्रतो गौरी सौरिः कान्ता सुरेश्वरः। नारायणी हृषीकेशः पद्महस्ता त्रिविक्रमः माधवी पद्मनाभश्च स्वर्णवर्णा निरीश्वरः। सती पीताम्बरः शान्ता वनमाली क्षमानघः जयप्रदा बलिध्वंसी वसुधा पुरुषोत्तमः। राज्यप्रदाखिलाधारो मायाकंसविदारणः। महेश्वरी महादेवो परमा पुण्यविग्रह। रमामुकुन्दः सुमुखी मुचुकुन्दवरप्रदः। वेदवेद्याब्धिजा माता सुरूपार्केन्दुलोचनः। पुण्याङ्गना पुण्यपादो पावनी पुण्यकीर्तनः। विश्वप्रिया विश्वनाथो वाग्रूपी वासवानुजः। सरस्वती स्वर्णगर्भो गायत्री गोपिकाप्रियः। यज्ञरूपा यज्ञभोक्ता भक्ताभीष्टप्रदा गुरुः। स्तोत्रक्रिया स्तोत्रकारः सुकुमारे सुवर्णकः। मानिनी मन्दरधरो सावित्री जन्मवर्जितः। मन्त्रगोप्त्री महेश्वासो योगिनी योगवल्लभः। जयप्रदा जयकरः रक्षित्री सर्वरक्षकः। अष्टोत्तरशतं नाम्नां लक्ष्म्या नारायणस्य च यः पठेत् प्रातरुत्थाय सर्वदा विजयी भवेत्। राजा उवाच। श्रियः कान्त नमस्तेऽस्तु श्रीपते पीतवाससे। श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातन। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावना। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविना। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत् कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपरायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं। यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैः मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै।